साधयामि ओमो देवनमस्तुभ्यं वेदो भक्तिं निरञ्जनमः ओम देवी माधवधरीं देवास्तां विश्वमकक्षितलिच्చి मातृदेवो भव पितृदेवो भव आचार्यदेवो भव नारायण समारम्भां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् आद्यः नमस्कारं చేసుకోండి ఒకసారి ఆజన్య ప్రాణానాయం యా ఓం కేశవాయ నమః పాకండి మూడు సార్లు ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः शंभवे जमयोगवे नमः शंकराय जमयस्कराय नमः शिवाय शिवराय विष्णुवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामाय नमः श्रीधराय नमः ऋषिकेशाय नमः प्रणाय नमः दामोदराय नमः चंद्राय नमः वासुदेवाय नमः विष्णुवाय नमः रुद्राय नमः पुरुषोत्तमाय नमः लोकराय नमः नारायणाय नमः शिवाय नमः देवाय नमः गोविंदाय नमः सह परिवाराणां सह बांधवानां क्षेम स्थेम धैर्य स्थैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं मम जन्म नक्षत्र पूर्वक जन्म राशि वशात् नाम नक्षत्र पूर्वक नाम राशि वशात् जन्म लग्न वशात् कालचक्र वशात् दुष्यगुण वशात् निर्दोष वशात् विंशोत्तरी दश अधिपति वशात् अंतर्दश अधिपति वशात् नवांश द्वादशांश षोडशांश विंशांश त्रिंशांश षष्ठांश वशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्यता सिद्ध्यर्थं ग्रहबाधा ग्रहदोष निवारणपूर्वक ग्रह अत्यंत आनुकूल्यता सिद्ध्यर्थं मम इष्टग्रह दोषग्रह नरदृष्टि निवारणार्थं सर्व शत्रुभय निवारणार्थं सर्व शत्रु पराजित द्वारा मम विजय सिद्ध्यर्थं मम इष्टदेवता कुलदेवता ग्रामदेवता गृहदेवता सहित भ्रमरांब समेत मल्लिकार्जुन महास्वामी देवता पार्वती समेत राजराजेश्वर महास्वामी देवता अनुग्रह सिद्ध्यर्थं धर्मपुरी लक्ष्मी नरसिंह देवता अनुग्रह सिद्ध्यर्थं कोंडगट्टु आंजनेय महास्वामी देवता अनुग्रह सिद्ध्यर्थं भासर ज्ञान सरस्वती देवता अनुग्रह सिद्ध्यर्थं राजभटे उस्नाबाद रेणुका इल्लम्म देवता अनुग्रह प्राप्त्यर्थं कोत्तकोंड भद्रकाली समेत वीरभद्रस्वामी देवता अनुग्रह सिद्ध्यर्थं कुमरवेल्ली मल्लिकार्जुन महास्वामी देवता अनुग्रह सिद्ध्यर्थं कोट्लपल्ली स्वयंभू राजराजेश्वर महास्वामी अनुग्रह प्राप्त्यर्थं
ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम ज्ञानाय स्वाहा ओम ज्ञानाय स्वाहा ओम समानाय स्वाहा नमस्ते पूर्वावशमुत्तरावशं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मुखवासनार्थं ताम्बूलं भोगे बले जगत्पूरे ताम्बूलं भोगे बल ताम्बूलं समर्पयामि ताम्बूलचरणानन्तरं शुद्धा समर्पयामि कर्पूर नीराजनम् हर्यप्रियां मे गोपाय दीपं दर्शयामि पार्वतीपदे हर हर महादेव सत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि आञ्जनेयं समर्पयामि छत्रचामरहान्दोलिक नृत्यके समतवेदराजोपचार चुक्योपचार भक्त्योपचार मन्त्रोपचार वासोपचार पूजां समर्पयामि वक्रतुण्ड महाकाय निर्विघ्नं पूर्वेदेव सर्वकार्येषु सर्वदा महागणाधिप्रसादं नमस्कारमयि ओम ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदे ब्रह्मणस्पदावदे ब्रह्मणो ब्रह्मणस्पदा पदावदे पदानो नावदे पदानो नारस्वन्दं सुन्वन्नारस्वदाय नमः आचमनं समर्पयामि देवाय नमः समर्पयामि नमः चरुत्राय च नमः साम्राय च अरुणाय च नमः सिंहाय च सुपतये च नमः उग्राय च भीमाय च नमः देवाय च दूरेवताय च नमः हरिये च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च मयाय च गोविन्दाय च नमः पाण्याय च वाण्याय च भद्रन्याय च समर्पयामि ज्येष्ठाय नमः वस्त्रादं समर्पयामि ज्येष्ठाय नमः समर्पयामि रुद्राय नमः आवरणार्थम् अक्षतान् समर्पयामि नमः श्री चन्दनं कालाय नमः दिव्य श्री चन्दनं समर्पयामि अलविकरणाय नमः अक्षतान् समर्पयामि अलविकरणाय नमः पुष्पाणि पूजयामि भवाय देवाय नमः शंकराय देवाय नमः ईशानाय देवाय नमः देवाय नमः देवाय नमः देवाय नमः देवाय नमः देवस्य पत्ये नमः देवस्य कर्पूर नीराजनम् मंगलमन्दो घोराहर नाभारं भूनीवे भवानी वरा मंगलमन्दो घोराहर नाभारं भूनीवे भवानी
కనులార నిన్ను చూడ మనసున్నది జీవనమేమో పరికింప క్షణమైనది కనవేమయా ఓ కరుణామయా కనవేమయా ఓ కరుణామయా ఈ కనికరము లేకుండా మనలేమయా ప్రపత్యామి పరమే శ్రీమంత్రము సాంతం పంచావత్సంచేతో మమదేవో ప్రాయం సహయానందం సకలం పరిపూర్ణం సర్వం బ్రహ్మేదే నిర్గుణమే ప్రతివాద్యం ఏ దేవ దేనాధీశ్వరా ఏ కరుణాసాగరా ఏ గంగాధారా ఏ దేవ కైలాస నివాసా గౌరీ వల్లాభ చిరజాక్షోభోజే రాజన్నాదేవారా చిరచిత నీలాకంఠా వేద గోచార అనరంగాహారాది ఆనందమగానో ఏ దేవ దేనాధీశ్వరా ఏ కరుణాసాగరా ఏ గంగాధారా ఏ దేవ ముఖ్యాత్మాగా మా సేవా గైకోని మా పూజ గైకోని మమ్మల్ని రక్షించు